नमस्काराः। अद्य वैयाकरणभूषणसारस्य धात्वर्थप्रकरणे षोडशः पाठः। मार्च् मासस्य 7 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। भूषणसारस्य धात्वर्थप्रकरणे सप्तानां कारिकाणाम् अर्थः अस्माभिः अवगतः। तत्र भूषणसारः भट्टोजीदीक्षितानां वैयाकरणमतोन्मज्जनकारिकाणां व्याख्यारूपः। तत्र प्रथमकारिका दीक्षितानां मङ्गलरूप, फणिभाषितभाष्याब्धेः शब्दकौस्तुभ उद्धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते इत्यनेन भट्टोजीदीक्षिताः स्वग्रन्थस्य भाष्यमूलकत्वं तस्माच्च प्रामाण्यं साधयन्ति। प्रकरणस्य द्वितीया कारिका अत्यन्तं प्रमुखा कारिका फलव्यापारयोर्धातुः आश्रयेतु तिङस्मृताः फले प्रधानं व्यापारस्तिङर्थस्तु विशेषणम् इत्यनेन फलव्यापारौ धात्वर्थः, कर्तृकर्मणि तिङर्थः, व्यापारमुख्यविशेष्यकः शाब्दबोधः वैयाकरणानां सिद्धान्तः इत्येवं धात्वर्थविषये वैयाकरणानां प्रमुखाः सिद्धान्ताः कथिताः भट्टोजीदीक्षितैः। तत्र भूषणसारस्य व्याख्याने तिङ् प्रत्ययानां कर्तृकर्मणोः शक्तिः इत्येतम् अंशं पूर्वपक्षनिराकरणपूर्वकं साधयति कौण्डभट्टः। ततः तृतीयायां कारिकायां फलव्यापारयोस्तत्र फले तङ्यक्चिणादयः व्यापारे शप्ष्णमाद्यास्तु द्योतयन्त्याश्रयान्वयम् इत्यनया यगादयः कर्मद्योतकाः शवादयः कर्तृद्योतकाः इति प्रतिपादितं दीक्षितैः। अयञ्च नियमः औत्सर्गिकः न तु सार्वत्रिकः। यगादीनां कर्मद्योतकत्वम् औत्सर्गिकं, क्वचित्तु बाधितमेव। यथा क्रमादमुं नारद इत्यबोधिसः इत्यत्र कर्त्रर्थे च्लेः चिन् प्रत्ययः विधीयते बुधधातोः। पुनश्च कर्मकर्तरिप्रयोगे पच्यते ओदनः स्वयमेव इत्यनेन कर्मवद्भाववशात् कर्तरि लकारे अपि यगादयः दृश्यन्ते। अतः औत्सर्गिकतया यगादयः कर्मद्योतकाः। वस्तुतस्तु यथोचितं ज्ञेयं द्योतकत्वं यथागमं शास्त्रम् अनुसृत्य प्रसङ्गौचित्यम् अनुसृत्य तिङां कर्तृद्योतकत्वं वा कर्मद्योतकत्वं वा ज्ञातव्यं भवति। तथा पञ्चम्यां कारिकायां व्यापारो भावना सैवोत्पादना सैव च क्रिया कृण्यो कर्मकथापत्तेर्न हि यत्नोऽर्थयिष्यते इत्यनया सर्वविधोऽपि व्यापारः आत्मनिष्ठः कृतिरूपः तथैव शरीरनिष्ठः भूतकारादिश्च वाच्यः फलमपि वाच्यम् इत्येतत् साधितम्। भावना लडादिषु लकारेषु अवाच्य इति मीमांसकानां मतम्। कृतिरेव वाच्या व्यापारः न वाच्यः इति नैयायिकानां मतम्। ज्ञाकृ इत्यादिषु व्यापार एव वाच्यः फलं न वाच्यम् इत्यपि नैयायिकानां मतम्। एतत् सर्वमपि खण्डयित्वा फलव्यापारयोः उभयोः वाच्यत्वं साधितम्। तस्मादेव फलव्यापार उभयवाचकत्वादेव कृञि धातोः सकर्मकत्वं तथा कर्मकर्तरिप्रयोगे कर्मवद्भावश्च सङ्गच्छते इत्यपि प्रतिपादितं षष्ठ्यां कारिकायां। किन्तु उत्पादनमेवातः कर्मवत् स्याद् यगाद्यपि कर्मकर्तर्यन्यथा तु न भवेत् तद् दृशेरिव इत्यनेन। अर्थात् यदि फलव्यापारयोरुभयोर्वाचकत्वं नास्ति तर्हि सकर्मकत्व अकर्मकत्व विभागः उच्छिद्येत।
क्रियः सकर्मकत्वमपि न स्यात्, कर्मकर्तरि क्रियते घटस्वयमेव इत्यादिषु कर्मवद्भावोऽपि न स्यात् इति आपत्तिः प्रदर्शिता। तत्र प्रसंगवशात् कर्मवद्भावः कुत्र भवति कुत्र न भवति इत्यपि कथितं, सिद्धान्तः कथितः। निर्वर्त्ये च विकार्ये च कर्मवद्भाव इष्यते न तु प्राप्ये कर्मणीति सिद्धान्तोऽत्र व्यवस्थितः। कर्म त्रिविधं भवति, निर्वर्त्यं विकार्यं प्राप्यम् इति। तत्र निर्वर्त्यकर्मणः विकार्यकर्मणश्च कर्मवद्भावः भवति, प्राप्यकर्मणस्तु कर्मवद्भावः न भवति इति सिद्धान्तः कथितः। एतावता किं जातं, फलव्यापारयोरुभयोर्वाचकत्वम् इति सिद्धान्तितम्। एवं सिद्ध्यतु फलव्यापारयोर्वाच्यत्वम्। लडाद्यन्ते भावनावाच्य इति प्राभाकरमतं। कृतिरेव वाच्या न व्यापारः, ज्ञाक्रियादिषु च फलम् अवाच्यम् इति नैयायिकमतं च निराकृतम्। पूर्वतनकारिकया, so the main karika is vyaparo bhavana saivotpadana, so taya ete prabhakaramatam nayayikamatam cha nirakritam. Phalavyaparayoh ubhayoh vachyatvam sadhitam, they are both vacyartha. Okay. Adhuna agrimakarikayam mandanamishramatasya khandanam arabhate. Purvam kimuktam prabhakaraha kim avadishuh bhavana ling लकारे एव भावना वाच्या, लडाद्यन्ते भावनायाः वाच्यत्वमेव नास्ति इति प्राभाकराः। सो प्राभाकराः अपि मीमांसकाः, मीमांसकेषु केचन तथा वदन्ति। अन्ये मीमांसकाः मण्डनमिश्रानुयायिनः ते तु लडादिषु भावनायाः वाच्यत्वम् अङ्गीकुर्वन्ति, किन्तु सा भावना प्रत्ययवाच्य, तिङ् प्रत्ययवाच्य न तु धातुवाच्य इति तेषां मतं। तस्य खण्डनम् इदानीं क्रियते। एतावता तु व्यापारः वाच्यः इति साधितं। केन वाच्यः, कस्य अर्थः व्यापारः इत्यंशः न परामृष्टः। अग्रे उच्यते। किन्तु आख्यातवाच्यैव सा भावना न धातोः प्राधान्येन प्रतीयमानस्य व्यापारस्य धात्वर्थतायाः प्रकृतिप्रत्ययार्थयोः प्रत्ययार्थस्य प्राधान्यम् इति न्यायविरुद्धत्वात् तदागमे हि दृश्यते इति न्यायविरुद्धत्वाच्च। सो मीमांसकानां मते भावना आख्यातवाच्या, आख्यातः नाम तन्मते तिङ् प्रत्ययः, प्रत्ययवाच्या भावना इति तेषां मतं। किमर्थं, प्राधान्येन प्रतीयमानस्य व्यापारस्य, व्यापारः प्रधानं, शाब्दबोधे व्यापारमुख्यविशेषकः अथवा भावना मुख्यविशेषकः शाब्दबोधः यथा वैयाकरणैः तथा मीमांसकैरपि अङ्गीक्रियते। अतः प्राधान्येन प्रतीयमानस्य व्यापारस्य धात्वर्थतायाः, यदि व्यापारः धात्वर्थः इति अङ्गीक्रियते तर्हि न्यायद्वयविरुद्धं स्यात्। किं न्यायद्वयं, प्रकृतिप्रत्ययार्थयोः प्रत्ययार्थस्य प्राधान्यम् इति न्यायविरुद्धत्वात् तदागमे हि दृश्यते इति न्यायविरुद्धत्वाच्च। एतन्न्यायद्वयमपि विरुध्यते इति कारणेन भावना आख्यातवाच्या न तु तिङ्वाच्या, क्षम्यताम्, आख्यातवाच्या न तु धातुवाच्या इति मीमांसकाः अवतिष्ठन्ते। तत्र प्रकृतिप्रत्ययौ सहार्थं ब्रूतः, तत्र प्रत्ययार्थः प्रधानम् इति प्रत्ययार्थप्राधान्यन्यायः। तदागमे हि तदृश्यते तस्य ज्ञानं यथान्येषाम् इति जैमिनिसूत्रेण तदागमन्यायः। Excuse me, I'll be back just one moment please.
sorry for the interruption. तदागमे हि तदृश्यते तस्य ज्ञानं यथान्येषाम् इति जैमिनिसूत्रम्। तत्र प्रत्ययार्थप्राधान्यन्यायः पूर्वमपि दृष्टः। यत्र प्रकृत्या कश्चन अर्थः अभिधीयते प्रत्ययेन च अपरः अर्थः अभिधीयते तयोः मध्ये प्रत्ययार्थः प्रधानं भवति। यथा दशरथ इति प्रकृतिः, ई इति अपत्यार्थकः प्रत्ययः, दाशरथिः इति रूपं। तत्र दाशरथिः गच्छति इति यदि उच्यते तत्र क्रियायां प्रत्ययार्थस्य अपत्यस्यैव अन्वयः, न तु प्रकृत्यर्थस्य दशरथस्य। अतः प्रत्ययार्थस्य प्राधान्यम् इति न्यायः। जैमिनिसूत्रे मीमांसासूत्रे तदागमे हि तदृश्यते तस्य ज्ञानं यथान्येषाम् इति क्वचित् उच्यते। यतः तदागमे तत्र पशुना यजेत इत्यादिषु पशुना इत्यत्र तृतीया एकवचनप्रत्ययः अस्ति। तत्र एकत्वं विवक्षितं वा न वा इति प्रसङ्गे तत्र प्रत्ययस्य आगमे तद्दृश्यते, नाम एकत्वमपि दृश्यते। तस्य ज्ञानं यथा अन्येषाम्। एवञ्च प्रत्ययस्य आगमे ये ये अर्थाः दृश्यन्ते तेषां सर्वेषां ज्ञानं भवति। अतः यथा अन्येषां नाम करणत्वादीनां ज्ञानं भवति तथा एकत्वस्यापि ज्ञानं भवत्येव इति जैमिनिसूत्रम्। एवञ्च अत्रापि पचति पचधातोः आख्यातागमे यत्र आख्यातः नाम तिङ् प्रत्ययः क्रियते तत्र प्राधान्येन भावनायाः प्रतीतिः भवति। यत्र तु पाचकः पचति इति पाचकः इत्यादौ आख्यातस्य अभावे भावनायाः अप्रतीतिः नाम प्राधान्येन भावना न प्रतीयते, तत्र कर्तुः एव प्राधान्यात्। एवञ्च आख्यातागमे प्रतीतिः भवति, आख्यातस्य अभावे प्रतीतिर्नास्ति इत्यतः आख्यातार्थः एव भावना तदागमन्यायेन इति मीमांसकानां मतम्। अन्वयव्यतिरेकाभ्याम् अन्वयः दृश्यते। आख्यातागमे भावनायाः प्रतीतिः इति अन्वयः, आख्याताभावे भावनायाः प्रतीत्यभावः इति व्यतिरेकः। एवम् अन्वयव्यतिरेकाभ्यां भावना आख्यातार्थः इति साधयन्ति मीमांसकाः। एवञ्च स्वयुक्त आख्यातार्थ व्यापार व्यधिकरण फलवाचकत्वं सकर्मकत्वम् आख्यातार्थ व्यापाराश्रयत्वं च कर्तृत्वं वाच्यम् इत्यादि वदन्तं मीमांसकं मन्यं प्रत्याह। एवञ्च किं भवति? पूर्वं किमुक्तं भावना यदि लडाद्यन्ते अवाच्य इत्युच्यते तदा केचन दोषाः वर्णिताः। सकर्मक अकर्मक विभागोच्छेदः, एवञ्च कर्तृत्वस्य अनुगतकर्तृत्वस्य वक्तुम् अशक्यत्वात् इत्यादयः दोषाः पूर्वम् उक्ताः। ते दोषास्तु इदानीं न सम्भवन्ति। भावनावाच्या किन्तु आख्यातवाच्या इत्यङ्गीकारे दोषाः न भवन्ति। सकर्मकत्वं वक्तुं शक्यते। कथं? वैयाकरणमते किमुक्तं? स्वार्थव्यापारव्यधिकरणफलवाचकत्वं। स्वम् इत्यनेन धातुः धात्वर्थः यः व्यापारः तस्मात् व्यधिकरणस्य फलस्य वाचकः यः धातुः सः सकर्मकः इति। तत्र मीमांसकमते किं क्रियते? स्वयुक्त आख्यातार्थव्यापार व्यधिकरण फलवाचकत्वम्। अत्रापि स्वम् इत्यनेन धातुः धातुना युक्तः यः आख्यातप्रत्ययः तदर्थः यः व्यापारः तद्व्यधिकरणफलस्य वाचकः स धातुश्चेत् सकर्मकः, अन्यथा अकर्मकः इत्येवं स्वार्थव्यापार इत्यपेक्षया स्वयुक्त आख्यातार्थव्यापार इति सकर्मकत्वस्य लक्षणं वदन्ति। किञ्च कर्तृत्वं नाम किम्? आख्यातार्थव्यापाराश्रयत्वं कर्तृत्वम्। अस्माभिः धात्वर्थव्यापाराश्रयत्वं कर्तृत्वम् इत्युच्यते, मीमांसकैस्तु आख्यातार्थव्यापाराश्रयत्वं कर्तृत्वम् इत्युच्यते। एवं च एतत् सर्वमपि मीमांसकमतस्य अनुवादः। So he is saying this is what the Mimamsakas argue. They say यदि व्यापारः धात्वर्थः इत्यङ्गीक्रियते तर्हि प्रकृतिप्रत्ययार्थयोः प्रत्ययार्थः प्रधानम् इति न्यायं विरुध्यते, तदागमन्यायः विरुध्यते। किञ्च भावनायाः आख्यातार्थत्वेऽपि दोषाः न सन्ति। सकर्मक अकर्मक विभागः सुसाधः। एवञ्च कर्तृत्वस्य लक्षणमपि साधयितुं शक्यम्।
अतः भावना आख्यातार्थः इति मीमांसकमतम्। श्रूयते वा? Are you able to hear me? There was no break. Fulla kettada? No, there was no. No, fulla kettadukka. I got a message saying connection is lost. Nalla kettadukka. Sari. अस्तु। अतः एवम् इत्यादि वदन्तं मीमांसकं प्रति। वस्तुतः मीमांसकः मीमांसकं मन्यः इत्युक्ते वस्तुतः पूर्वमपि कौण्डभट्टेन मङ्गलश्लोके प्रतिपादितं गौतमपाणि जैमिनि ढुण्ढिं गौतम जैमिनीय वचन व्याख्यातृभिर्दूषितान् सिद्धान्तान्। वस्तुतः गौतमस्य जैमिनेश्च सिद्धान्तः वैयाकरण सिद्धान्ते एव, तेषां व्याख्यातृभिः यदुक्तं तदेव दुष्टम् इति। अतः अत्रापि मीमांसकं मन्यः, आत्मानं मीमांसकं मन्यते इति मीमांसकं मन्यः। एवं विद्वं मन्यः, पण्डितं मन्यः इत्यादि प्रयुज्यन्ते। आत्मानं पण्डितं मन्यते, वस्तुतः पण्डितः न, किन्तु आत्मानं पण्डितः इति आत्मानं चिन्तयति। He who thinks of himself as a scholar. मीमांसकं मन्यः, he who thinks of himself as a मीमांसक। इत्युक्ते सः वस्तुतः मीमांसक मतं न जानाति, केवलं मीमांसकं मन्यः, आत्मानं मीमांसकं भावयन् एवं मीमांसक सिद्धान्तं विपरीततया प्रतिपादयति इति भावः कौण्डभट्टस्य। तं प्रति आह। एवं ये मीमांसकाः वदन्ति तान् एषः उत्तरति। इदम् अष्टमकारिकायाः अवतरणं। सो ऑल दिस इज द प्रिल्यूड टू द 8th कारिका। अष्टमकारिकायां व्यापारस्य धात्वर्थवाच्यत्वं साधयति भट्टोजिदीक्षितः। तस्य अवतरणिकारूपेण एतत् वदति। तस्मात् करोतिर्धातोः स्याद् व्याख्यानं नत्वसौतिङां पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि इत्येषा अष्टमी कारिका। तस्मात् करोतिः धातोः व्याख्यानं स्यात्, न तु असौतिङां व्याख्यानं। पक्ववान् कृतवान् पाकं किं कृतं पक्वम् इत्यादिषु पचति पाकं करोति, पक्ववान् कृतवान् पाकं किं कृतं पक्वम् इत्यादिषु करोतिः धातोः व्याख्यानं स्यात् न त्वसौतिङां। पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि। तस्मात् अभिप्रायस्थ हेतोः किमुक्तं पूर्वं फलव्यापारयोः उभयोः वाच्यत्वं भवति इत्युक्तम्। स च इत्थं फलमात्रस्य धात्वर्थत्वे ग्रामोगमनवान् इति प्रयोगापत्तिः संयोगाश्रयत्वात्। नौ फलव्यापारयोर्धातुः फलं व्यापारश्च उभयमपि धात्वर्थः इति प्रतिज्ञातम्। यदि तु फलमात्रं धात्वर्थः भावना आख्यातार्थः इति स्वीक्रियते तर्हि कः दोषः? ग्रामो गमनवान् इति प्रयोगापत्तिः संयोगाश्रयत्वात्। ग्रामो गमनवान् इति प्रयोगः भवितुम् अर्हति, वस्तुतः नेष्यते। चैत्रः गमनवान् इति भवति, ग्रामो गमनवान् इति न भवति, यतोहि ग्रामः न गच्छति। गमनम् इति रूपं, तत्र गम् इति धातुः, ल्युट् इति प्रत्ययः भावार्थकः, ल्युट् च इति सूत्रेण विहितः। तस्य अर्थः कः इति चेत् भावार्थः इत्युच्यते। भावः नाम कः? भावो नाम धात्वर्थः। धातोः यः अर्थः स एव अर्थः प्रत्ययेनापि बुध्यते इति भावपदार्थः। सामान्यतः कृत् प्रत्ययाः कर्तृर्थे विधीयन्ते कर्तरिकृत् इत्यनेन। अयं तु भावार्थे प्रत्ययः। भावो नाम धात्वर्थः इत्युक्तम्। यदि फलमात्रं धात्वर्थः तर्हि गमनम् इत्यस्य कः अर्थः? फलम् एव अर्थः। किं फलम्? उत्तरदेशसंयोगः फलम्। तर्हि उत्तरदेशसंयोगः गमनम् इति पदस्य अर्थः। संयोगः सर्वदा द्विष्ठः। संयोग, association always exists in two things. It is not only in one.
इदानीं चैत्रस्य ग्रामेण सह यत्र संयोगः सः संयोगः चैत्रे अपि भवति तथैव ग्रामे अपि भवति। एवञ्च अयं संयोगः ग्रामे अपि अस्ति। यथा चैत्रे चैत्रः ग्रामं गच्छति इत्यत्र संयोगः यथा चैत्रे अस्ति तथा ग्रामे अपि सः संयोगः अस्त्येव। अतः ग्रामोगमनवान् इति प्रयोगः भवति इति आपत्तिः वस्तुतः नेष्यते। सिद्धान्ते किं भवति? फलव्यापारौ उभावपि धात्वर्थः, तदा गमनम् इत्यस्य कः अर्थः? उत्तरदेश संयोगानुकूल व्यापारः धात्वर्थः यः स एव पदस्यापि अर्थः। अतः उत्तरदेश संयोगानुकूल व्यापारः गमनम् इत्यस्य अर्थः। इदानीं ग्रामोगमनवान् इति न भवति, यतः व्यापारः ग्रामे नास्ति। So Rama does not have the action which leads to Uttaradesh Sanyoga. It only has Sanyoga. अतः फलमात्रस्य धात्वर्थत्वे ग्रामो गमनवान् इति प्रयोगापत्तिः। संयोगाश्रयत्वात्, संयोगः फलं, फलाश्रयत्वात् कर्म ग्रामः यः अस्ति सः तत्र तस्य विषये ग्रामो गमनवान् इति प्रयोगः स्यात् इत्यापत्तिः। किञ्च यदि फलमात्रं धात्वर्थः तर्हि फल अनुत्पाददशायां व्यापारसत्त्वे पाको भवति इति अनापत्तिः। पाकः इत्यस्ति पच धातोः घञ् इति प्रत्ययः, सोऽपि भावार्थकः। भावे इति सूत्रेणैव घञ् प्रत्ययः। पाको भवति इत्यत्र पाकशब्दस्य इदानीं कः अर्थः? विक्लित्तिः इत्यर्थः। तर्हि विक्लित्तिः भवति, विक्लित्तेः वर्तमानत्वं कदा? यदा फलम् अस्ति। अतः फल अनुत्पाददशायां यदा तु विक्लित्तिः न सम्पन्ना, इदानीमेव पाककार्यम् आरब्धं, तदा किं भवति? व्यापारः अस्ति। वस्तुतः पाकानुकूल विक्लित्यनुकूल व्यापारः वर्तमानः, तथापि फलस्य वर्तमानत्वमेव पाको भवति इत्यनेन उच्यते इत्यतः पाको भवति इति प्रयोगः न स्यात्। वस्तुतः इष्यते, यदा पाककार्यम् आरब्धं तदैव पाको भवति इति प्रयोगः इष्यते, यतोहि व्यापारस्य वर्तमानत्वम् एव अस्माभिः विवक्ष्यते। यदि फलमात्रं धात्वर्थः तर्हि पाकशब्दस्य फलमात्रमर्थः। तथा सति पाकस्य वर्तमानत्वे विक्लित्तेः वर्तमानत्वे एव वर्तमानकालिकप्रयोगः स्यात्, व्यापारस्य वर्तमानकालिकत्वे वर्तमानप्रयोगः न स्यात् इति आपत्तिः। किञ्च व्यापारविगमे व्यापारस्य समाप्तौ फलसत्त्वे, फलं तु अस्ति, विक्लित्तिः दृश्यते। तण्डुलं पक्वं, घण्टाद्वयात् पूर्वमेव पक्वम्, इदानीं तु यदस्ति तत्र फलं दृश्यते, विक्लित्तिः। तर्हि पाको विद्यते, अर्थात् पचति इति। पाको विद्यते इत्यस्य पचति इत्यर्थः। पाको विद्यते इति आपत्तिः। किमर्थं? पाकशब्दस्य विक्लित्तिमात्रम् अर्थः, विक्लित्तिस्तु अस्ति। अतः व्यापारविगमे फलसत्त्वे यद्यपि पाककार्यम् इदानीं न चलति तदापि पाको विद्यते इति प्रयोगः स्यात् इति आपत्तिः। So apatti always means there would be such usage which is not actually correct. Okay? अतएव आपत्तिः इत्युच्यते। सिद्धान्ते तु पाकशब्दः भावार्थकघयन्तः, अतः तेन विक्लित्तिः तदनुकूलः व्यापारः उभयम् उच्यते। अतः व्यापारस्य वर्तमानत्वे वर्तमानकालप्रयोगः, व्यापारस्य भूतत्वे भूतप्रयोगः इति सिद्धान्ते संगच्छते, फलमात्रस्य धात्वर्थत्वे न संगच्छते। यत्तु भावप्रत्ययस्य घयादेः अनुकूल व्यापारवाचकत्वात् न अनुपपत्तिः इति तन्न कर्त्राख्यातवत् कर्तरिकृत इत्यतः एव तद्विधानलाभे भावे विधायक अनुशासन वैयर्थ्यापत्तेः तद्विरोधापत्तेश्च। तत्र मीमांसकाः किं वदन्ति? अस्माभिः दोषत्रयं दर्शितं।
किं ग्रामो गमनवान् इति प्रयोगः स्यात्। यदि व्यापारस्य धात्वर्थत्वं नास्ति तर्हि ग्रामो गमनवान् इति आपत्तिः व्यापारसत्त्वेऽपि पाको भवति इत्यस्य अनापत्तिः व्यापारविगमे फलसत्त्वे पाको विद्यते इत्यापत्तिः इति त्रेधा आपत्तिः दर्शिता। तत्र मीमांसकैरुच्यते भावे घयादयः विधीयन्ते। बहवः प्रत्ययाः सन्ति, यथा क्तिन्, स्त्रियां क्तिन् प्रत्ययः, तस्मिन् अर्थे केचन प्रत्ययाः सन्ति, घञ् प्रत्ययः, ल्युट् प्रत्ययः, एवं बहवः प्रत्ययाः सन्ति। तेषां कः अर्थः? धात्वनुकूलव्यापारः भावः। भावो नाम कः? वैयाकरणैरुच्यते धात्वर्थः एव भावः इति, किन्तु मीमांसका वदन्ति धात्वर्थ अनुकूलव्यापारः भावः। धात्वर्थं यः जनयति प्रयोजयति तादृशः एव भावः इति वदामः। तथा सति भावे यत्र प्रत्ययः विधीयते तत्र व्यापारस्यापि भानं भवति। अतः गमनम् इत्युक्ते धात्वर्थः संयोगः, तदनुकूलव्यापारः भावपद प्रत्ययार्थः। अतः उत्तरदेशसंयोगानुकूलः व्यापारः गमनशब्दस्य अर्थः। एवं विक्लित्यनुकूलः व्यापारः पाकशब्दस्य अर्थः। एवं चेत् सर्वं सुगमम्। यत्र व्यापारस्य भानमस्ति तत्र ग्रामो गमनवान् इति न भवति, व्यापारस्य वर्तमानत्वे एव पाको भवति इत्यादि प्रयोगाः सिद्ध्यन्ति इति तेषां मतम्। किन्तु तदुच्यते, अत्र उच्यते तत् न। यत्तु भावप्रत्ययस्य घयादेः अनुकूलव्यापारवाचकत्वात् न अनुपपत्तिः इति तन्न कर्त्राख्यातवत् कर्तरिकृत् इत्यतः एव तद्विधानलाभे। किमुच्यते मीमांसकैः यदि स्मर्यते प्रथमकारिकायामप्युक्तं तिङन्ते लःकर्मणि च भावे च कर्मकेभ्यः इति सूत्रे कर्तरिकृत् इत्यस्मात् सूत्रात् कर्तरि इति अनुवर्त्यते। इदानीं लः कर्तरि कर्मणि च स्युः इति सूत्रार्थः। तत्र कर्तरि कर्मणि इत्यस्य कः अर्थः स्वीकृतः? Do you remember what do the Mimamsakas say is the meaning of कर्तरि and कर्मणि in लः कर्मणि च भावे च कर्मकेभ्यः? किमुक्तं तैः? धर्मपरकत्वम् अङ्गीकृतं। वस्तुतः कर्तरि कर्मणि इति धर्मिपरकत्वेन निर्देशः, किन्तु धर्मपरत्वेन व्याख्याने कर्तृत्वं कर्मत्वं, कर्तृत्वं नाम कृतिः, कर्मत्वं नाम फलं, तदेव इति स्वीकृतम्। एवम् अत्रापि स्वीकर्तुं शक्यते किल। यत्र यत्र भावे कश्चित् प्रत्ययः इष्यते तस्मिन् सूत्रे कर्तरिकृत् इत्यतः कर्तरि इति अनुवर्तते, तत्र कर्तृत्वं नाम कृतौ शक्तिः इति स्वीकुर्मः। एवं च कर्तरिकृत् इत्यतः एव तद्विधानलाभे। किम् कृत्यर्थक प्रत्ययस्य विधानलाभे भावे विधायक अनुशासन वैयर्थ्यापत्तिः। एवञ्च यत्र यत्र भावे इति पृथक् विधीयते पाणिनिना तत्सर्वमपि व्यर्थम्। कर्तरिकृत् इत्यतः एव सिद्ध्यति। तर्हि भावे इति पुनः किमर्थं वक्तव्यम्? तद्विरोधापत्तेश्च विशिष्य विहितत्वादेव ज्ञायते भावपदार्थः भिन्नः। सो इट इज डिफरेंट फ्रॉम द कर्तृत्व इति तेनैव ज्ञायते। यत्तु भावप्रत्ययस्य घयादेः अनुकूलव्यापारवाचकत्वात् न अनुपपत्तिः इति तन्न कर्त्राख्यातवत् कर्तरिकृत् इत्यतः एव तद्विधानलाभे भावे विधायक अनुशासन वैयर्थ्यापत्तेः तद्विरोधापत्तेश्च। अथ व्यापारोऽपि धात्वर्थः इति अभ्युपेयम् इति चेत् तर्हि धातुतः एव सकलव्यापारलाभ संभवेन आख्यातस्य पृथक् शक्तिकल्पने गौरवम् इति।
तत्र किमुच्यते मीमांसकैः नव्यमीमांसकाः इति केचन सन्ति सो मीमांसकेषु बहवः अन्तर्गणाः भाट्टाः प्राभाकराः मण्डनमिश्रमतायनः नव्यमीमांसकाः इत्यादि भिन्नाः गणाः सन्ति तत्र नव्यमीमांसकाः वदन्ति फलव्यापारौ धात्वर्थः भवतु तद्व्यापारानुकूला कृतिरूपा भावना तु प्रत्ययार्थः सो सिमिलर टू नैयायिकास् दे से फलं शरीरनिष्ठः व्यापारश्च धात्वर्थः इति स्वीकुर्मः तद्व्यापार अनुकूला भावना कीदृशी सा कृतिरूपा सा तु प्रत्ययार्थः तस्याः एव प्राधान्यं प्रत्ययार्थस्य प्राधान्यम् इति मीमांसकानाम् आग्रहः अतः धात्वर्थः अपि भवतु व्यापारः प्रत्ययार्थः अपि कृतिः इति स्वीकुर्मः तस्याः एव प्राधान्यं भवतु सो बोथ साइड्स आर सैटिस्फाइड सो यदि फलमात्रं धात्वर्थः तर्हि ग्रामो गमनवान् इत्यादि दोषाः भवन्ति युक्तं तदिदानीं न भवति यतोहि फलमात्रं धात्वर्थः न फलेन सह व्यापारोऽपि धात्वर्थः किञ्च यदि व्यापारः धात्वर्थः तर्हि प्रत्ययार्थ न्यायविरोधः तदागमन्यायविरोधः इत्युक्तं तदपि न भवति यतोहि प्रत्ययार्थः अपि भावना एवञ्च सर्वं सम्यक् इति केचन मीमांसकाः अथ व्यापारोऽपि धात्वर्थः इति अभ्युपेयं नाम अङ्गीकर्तव्यम् इत्यर्थः इति चेत् तर्हि धातुतः एव सकलव्यापारलाभसम्भवेन आख्यातस्य पृथक् शक्तिकल्पने गौरवम् इदानीं किमुक्तं कश्चिद् व्यापारः धात्वर्थः कश्चित् तिङर्थः इति गौरवम् सो व्यापारे शरीरनिष्ठः व्यापारः धातुना लभ्यते इति धातोः अपि व्यापारे शक्तिः कल्पनीया एवञ्च तद्व्यापारानुकूला कृतिः प्रत्ययार्थः इति प्रत्ययस्यापि कृतौ शक्तिः कल्पनीया एवं शक्तिद्वयं कल्पनीयं भवति तदपेक्षया सर्वविधोऽपि व्यापारः धात्वर्थः इति एका एव शक्तिः कल्प्यताम् व्यापारपदेन यद्यद् गृह्यते व्यापारो भावना उत्पादना क्रिया इत्यादि सर्वमपि धात्वर्थ एव इति स्वीकारे लाघवं भवति इति वैयाकरणानां मतम् अथ व्यापारोऽपि धात्वर्थः इति अभ्युपेयम् इति चेत् तर्हि धातुत एव सकलव्यापारलाभसम्भवेन आख्यातस्य पृथक् शक्तिकल्पने गौरवम् इति उच्यते okay this is one part clear any questions अग्रे गच्छामः तस्मात् करोतिर्धातोः स्याद् व्याख्यानं नत्वसौ तिङाम् इत्युच्यते तस्य तस्मात् इत्यस्य कः अर्थः फलव्यापारयोः उभयोरपि धातुवाच्यत्वात् इत्यर्थः नो चेत् कः के आपत्तयः इति काः आपत्तयः इति कौण्डभट्टेन दर्शितम् इदानीं पचति इत्यस्य पाकं करोति इति विवरणात्मा करोतिः धातोरेव व्याख्यानम् अथवा विवरणम् अतः तदपि न आख्यातार्थत्वसाधकम् इति भावः करोतिर्धातोः स्याद् व्याख्यानं न त्वसौ तिङाम् इति कारिकायाः प्रथमपादे उच्यते कोऽर्थः पचति इत्यस्य विवरणं दीयते पाकं करोति इति तत्र पाकः इति धात्वंशस्य विवरणं करोति इति प्रत्ययांशस्य विवरणम् इति मीमांसकाः पचति इत्यस्य पाकं करोति इति विवरणात्मा करोतिः धातोरेव व्याख्यानं न प्रत्ययस्य इति मीमांसकाः वदन्ति अतः पाकः इति धातोः विवरणं करोति इति प्रत्ययस्य विवरणं कृ धातुना प्रत्ययः विव्रियते इत्यतः भावना प्रत्ययार्थः
इति मीमांसकाः। मीमांसकोक्तं बाधकम् उद्धरन् तन्मतं दूषयति न तु इत्यादिना। अत एव दीक्षितैः किमुच्यते, करोति हि धातोः स्याद् व्याख्यानं न तु असौ तिङाम्। तिङ् प्रत्ययानाम् अर्थः इति न वक्तव्यम्। वस्तुतस्तु यद्यपि पाकं करोति इति दृश्यते, तत्र क्री धातुः धातोरेव विवरणं भवति इति वदति। नासौ तिङां व्याख्यानं पक्ववान् इत्यादौ अनन्वयापत्तेः। So he says करोति इत्यत्र कृ धातुः तिङ् प्रत्ययानां व्याख्यानम् इत्युच्यते, तन्न। किमर्थं? पक्ववान् इत्यादौ अनन्वयापत्तेः। पक्ववान् इति रूपमस्ति, यथा पचति तथा पक्ववान्। भूतकाले क्तवतु प्रत्यये पक्ववान् इति। तत्र किं विवरणं दीयते? पाकं कृतवान्। पक्ववान् इत्यस्य कोऽर्थः? पाकं कृतवान्। समानया रीत्या, जस्ट लाइक वी एनालाइज देयर, यदि पाकम् इति धात्वंशस्य कृतवान् इति प्रत्ययांशस्य च कृतवान् इति प्रत्ययांशस्य च विवरणम् इति भवति, तर्हि किं भवति? क्तवतु प्रत्ययः। पक्ववान् इत्यत्र क्तवतु प्रत्ययः, पचति इत्यत्र तिङ् प्रत्ययः आसीत्, अत्र क्तवतु। यथा तत्र तिङ् प्रत्ययस्य भावना अर्थः इत्युक्तं, तथा अत्र क्तवतु प्रत्ययस्यापि भावना अर्थः इति वक्तव्यं भवति। किन्तु वस्तुतः क्तवतु प्रत्ययः कर्तृर्थकः। पक्ववान्, पक्ववन्तौ, पक्ववन्तः इति कर्तारम् एव बोधयति, न तु भावनाम्। So it is a similar argument which you can give even for the कृदन्तास्। करोतिना विवरणं न केवलं तिङन्तेषु दृश्यते, अपि तु कृदन्तेष्वपि दृश्यते। यदि तिङन्ते प्रत्ययभागः करोतिना विव्रियते, अतः भावना प्रत्ययार्थः इत्युच्यते, तर्हि अत्रापि प्रत्ययार्थः भावना इति वक्तव्यम् इति एकः अंशः। द्वितीयोऽपि अंशः अस्ति अत्र, पक्ववान् इत्यादौ अनन्वयापत्तेः। कः अनन्वयः इति द्रष्टव्यम्। अयं भावः प्रकृतिप्रत्ययौ सहार्थं ब्रूतः, तयोः प्रत्ययार्थः प्रधानम् इत्यत्र हि विशेष्यतया प्रकृत्यर्थप्रकारकबोधं प्रति तदुत्तरप्रत्ययजन्य उपस्थितिर्हेतुः इति कार्यकारणभावः फलितः। प्रकृत्यर्थ प्रकारक बोधं प्रति, यत्र प्रकृत्यर्थः प्रकारः नाम विशेषणीभूतः भवति, तादृश ज्ञानं प्रति तदुत्तर प्रत्ययजन्य उपस्थितिः हेतुः। अर्थात् प्रकृत्यर्थः कश्चिदस्ति, तदुत्तरं यः प्रत्ययः तस्य कश्चिदर्थः। यत्र प्रत्ययार्थः अस्ति, प्रत्ययजन्य काचिदुपस्थितिः, तत्र प्रकृत्यर्थ प्रकारक बोधः, प्रकृत्यर्थः विशेषणं भवति इति कार्यकारणभावः। स एव अर्थः। इट इज जस्ट पुटिंग दिस इन अ डिफरेंट लैंग्वेज। Okay, so this prakaraka bodha, hetu, karyakarana they are all a part of the language of Naiyayikas. Okay, so what we say in normal words, we say pratyayartha pradhanam. Pradhanam ityartya kaha arthaha? प्रकृत्यर्थ प्रकारक बोधं प्रति तदुत्तर प्रत्ययजन्य उपस्थितिः हेतुः इत्यर्थः। स एव कार्यकारणभावः इत्युच्यते। तथा च पक्ववान् इत्यत्र इदानीं किम् उक्तं? पक्ववान्, पच धातुः क्तवतु प्रत्ययः, तस्य विवरणं किं दीयते? पाकं कृतवान्। तत्र पाकम् इत्यत्र पाक इति प्रकृतिः, अम् इति प्रत्ययः। पक्ववान् इत्यस्य पाकं कृतवान् इत्युक्तम्। अत्र प्रत्ययार्थः प्रकृत्यर्थः पाकम्, एवं प्रत्ययार्थः कृतवान् इत्यस्ति। इदानीं पाकम् इत्यत्रापि पाक इति प्रकृतिः, अम् इति प्रत्ययः। तत्र अम् प्रत्ययार्थस्य कर्मणः प्राधान्यम्। अतः पाकम् इत्यनेन किमुच्यते? कर्मकारकम् उच्यते। एवं कृतवान् इत्यत्र कृ इति प्रकृतिः, क्तवतु इति प्रत्ययः। तत्र प्रत्ययार्थस्य कर्तुः प्राधान्यम्। So in the vivarana, from the word pakam, we understand karma as the main artha, pradhana artha, and kritavan ityanena karta bodhyate.
पाकम् इत्यनेन कर्म बोध्यते, कृतवान् इत्यनेन कर्ता। एवञ्च पक्ववान् इत्यत्र प्रकृत्यर्थः कर्म, प्रत्ययार्थः कर्ता इति वक्तव्यम्। इदानीं तयोः कथम् अन्वयः? यत्र अन्वयः भवति तत्र प्रत्ययार्थः प्रधानम्। इदानीं प्रकृत्यर्थः कर्म, प्रत्ययार्थः कर्ता। कर्तृकर्मणोः परस्पर अन्वये सति प्रत्ययार्थस्य प्राधान्यम् इति वक्तव्यम्। किन्तु प्रकृत्यर्थस्य प्रत्ययार्थस्य च अन्वयः एव वक्तुम् अशक्यः। किन्निमित्तं? कारकाणां क्रियायामेव अन्वयः न तु परस्परम्। सो कारकाणां परस्पर अन्वयः नास्ति। All the karakas relate to the kriya. Okay? यत्र रामः गच्छति, गृहं गच्छति, देवालयात् गच्छति, पद्भ्यां गच्छति। सो सर्वेषामपि कारकाणां साक्षात् क्रियया अन्वयः, न तु परस्परम्। So always karakas are directly related to the kriya and not to each other. रामस्य, इदानीं रामः देवालयात् गृहं पद्भ्यां गच्छति इति यदि वाक्यमस्ति तर्हि रामस्य गृहेण सह वा देवालयेन सह वा पद्भ्यां सह वा सम्बन्धः नास्ति. There is no direct anvaya of a karaka with any other padartha. Okay, it will always directly relate to the kriya. कारकाणां क्रियायामेव अन्वयः न तु परस्परम्। एतत्तु मीमांसकैरपि अङ्गीक्रियते। अरुणाधिकरणं, so we have seen अरुणाधिकरण earlier. अरुणया पिङ्गाक्ष्या एकहायन्या सोमं क्रीणाति इति। तत्र अरुणया पिङ्गाक्ष्या एकहायन्या इति तृतीयान्ताः सन्ति, बहवस्तृतीयान्ताः। तैः सर्वैः करणमुच्यते। तत्र परस्पर अन्वयः न, सर्वेषां क्रियायामेव अन्वयः इति मीमांसकैः प्रतिपादितः। Okay? So the मीमांसकास् themselves say तत्र क्रियायामेव अन्वयः। अस्मद्रीत्या वक्ष्यमाण अस्मत्, ततश्च अरुणाधिकरणोक्तरीत्या वक्ष्यमाण अस्मद्रीत्या च अन्वय असम्भवः। अस्मद्रीतिः का? क्रियात्वमेव कारकान्वयितावच्छेदकत्वम् इति सुबर्थनिर्णये वक्ष्यते। So after धात्वर्थनिर्णय he has सुबर्थनिर्णय, यत्र सः कथयति कारकान्वयिता अवच्छेदकत्वम्, कारकाणाम् अन्वयः, अन्वयस्य अवच्छेदकं किं? क्रियात्वम्. So it is the property of kriya which, that attribute which governs the अन्वय of karakas is kriyatva. अर्थात् यत्र क्रियात्वं तत्रैव कारकान्वयः इति अस्मद्रीत्या च अन्वय असम्भवः. So in पक्ववान् is पाकं कृतवान्, प्रकृत्यर्थः कर्म प्रत्ययार्थः कर्ता इति उच्यते चेत् अन्वय असम्भवः. You cannot relate कर्ता and कर्म to each other. परस्परम् अन्वय एव न भवति। तथा सति प्रकृतिप्रत्ययार्थयोः अन्वयनियमस्यैव अभावे, when you cannot relate prakriti and pratyaya to each other, क्व प्राधान्यबोधकः उक्तकार्यकारणभावः। तत्र प्रत्ययार्थस्य प्राधान्यं प्रकृत्यर्थप्रकारकशाब्दबोध प्रकृत्यर्थप्रकारकबोधं प्रति प्रत्ययजन्य उपस्थितिः हेतुः इत्यादि कार्यकारणभावस्तु दूरापास्तः। क्व, how do you even get to that कार्यकारणभाव? पाकं कृतवान् इति परस्परम् अन्वयः एव न भवति। प्रकृत्यर्थस्य कर्मणः प्रत्ययार्थस्य कर्तुश्च परस्पर अन्वयस्यैव अभावे तयोः कस्य प्राधान्यम् इति विचारस्तु कर्तुमेव न शक्यते। अतः सः नियमः एव न युक्तः। So he is saying that niyama which you say, that prakriti pratyayo sahartham brutah tatra pratyarthasya pradhanyam iti yaduchyate tadeva dushtam. So that niyama itself will not hold good if you are relying on that karya karana bhava and saying pakvavan is pakam kritavan. Nacha सम्बन्धमात्रमुक्तञ्च श्रुत्या धात्वर्थभावयोः तदेकांशनिमेषे तु व्यापारोऽस्या न विद्यते इति भाट्टकारिका. So there is a place where
The Mimamsaka say Jyotishtomena Swargakamo Yajeta iti Shrutihi Vedavakyam etat Jyotishtomena Swargakamaha Yajeta Tatra Yajeta ityatra Yaj iti dhatuhu Ting pratyayah vidhiling lakaraha Tatra Yaj iti dhatvarthaha Yagaha phalam प्रत्ययार्थः भावना इति तेषां सिद्धान्तः तथा सति कः अर्थः यजेत इत्यस्य कः अर्थः प्रकृतेः धातोः फलम् अर्थः प्रत्ययस्य भावना अर्थः कथं परस्परम् अन्वयः इति चेत् तत्र यागसम्बन्धिनी भावना इत्येव वाच्यार्थः न तु यागकरणिका भावना इति वदन्ति सम्बन्धमात्रम् उक्तं च श्रुत्या धात्वर्थ भावयोः धात्वर्थः फलं भावना प्रत्ययार्थः भावना तयोः सम्बन्धमात्रम् उक्तं श्रुत्या केवलः सम्बन्धः न तु क्रियाकारकरूपः सम्बन्धः तदेकांशनिवेशे तु तयोः नाम यागभावनयोः एकांशनिवेशे नाम क्रियाकारक भावरूप संबंध विशेष बोधने तो अस्याह श्रुतेः व्यापारः नाम अभिधा अथवा शक्तिः न विद्यते. So what they say is, even though whenever there is phala and vyapara, we say phalanukulah vyapara. So vyapara is we relate phala to vyapara directly because it is a kriya karaka bhava sambandha. Vyapara is kriya and phala is a karaka, okay, the karma karaka. Kintu te vadanti atra yaga sambandhini bhavana iti sambandha samanyam uchyate. It only gives a general relation. Remember, sambandha is samanya, kriya karaka is a special kind of relation. Karakatvam tu sambandha vishesha. It is a special kind of relation, whereas sambandha in general is something else. So atra kevalaha sambandhaha pratiyate na tu kriyakaraka bhavaha iti karika vidyate. Sambandhamatramuktam cha shrutya dhatvartha bhavayoho तदेकांश निवेशे तु व्यापारोऽस्य न विद्यते इति भट्टपादोक्तरीत्या कुमारिलभट्टैः उक्तमस्ति. तद्रीत्या सम्बन्धसामान्येन कारकाणाम् अन्वयः न च शङ्क्यः. अत्र न च इत्यस्य अन्वयः. तत्र मीमांसकाः वदन्ति सत्यं कारकाणां क्रियायामेव अन्वयः. तत्र कः सम्बन्धः? कारक क्रियाकारक संबंधः, सः संबंध विशेषः. अतः परस्परं कारकाणां क्रियाकारक संबंधः सः विशेष संबंधः न भवति. मास्तु संबंध सामान्येन अन्वयस्तु वक्तुं शक्यते. कश्चित् संबंधः अस्ति, सामान्यतया संबंधः अस्ति इति तु वक्तुं शक्यते इति चेत् तदपि न भवति. किमर्थं? योग्यता विरहात्. एवं इहापि नाम पाकं कृतवान्, पक्ववान् इत्यत्र धात्वर्थः कर्म, प्रत्ययार्थः कर्ता. एवं पाकसम्बन्धी कर्ता इति सामान्यतः बोधः भवतु इति चेत् यत्र विशेषरूपेण बोधः तत्र क्रियायाः अपेक्षा सामान्यरूपेण अन्वयः भवतु इति मीमांसकाः. किन्तु न भवति. किमर्थम्? कथं भवति अन्वयः? How do you relate words? आदौ पदानां शक्तिग्रहः. Okay, first you understand the meaning of the different components. ततः पदार्थ उपस्थितिः. शक्तिग्रहे सति पदार्थाः उपतिष्ठन्ते. So you get the meanings out of different components. ततः योग्यता निर्णयः. After that you have to decide if the arthas have the yogyata of being related to each other. So we will the Shabda Bodha, for understanding something there are 3 or 4 factors which are required. Akanksha, Yogyata, Sannidhi and Tatparya is the 4th one. They are called Shabda Bodha Sahakari Karanani. So even though you have words stringed together, you will not have meaning. Shabda Bodha na bhavati. Kutra na bhavati? Akanksha nasti chen na bhavati. Yatha Gaurashvah Purusho Hasti. So you have a random collection of words. Parasparam Akanksha nasti. There is no Akanksha.
If you say gachati ityukte kah gachati iti akanksha. Evam Ramah ityukte Ramah king karoti iti akanksha. Ramah gachati ityukte akanksha purna. So there is a akanksha for each other in a proper sentence. When there is no akanksha, there is no shabda bodha. Evam sannidhi. The words need to be told close to each other. Say I say ghatam now, and then after half an hour I say anaya. Nobody will understand it. I mean, you won't even remember that I said ghatam or relate it. Okay, ataha sannidhihi apekshita. Yogyata. Vanhina sinchati. Sprinkles with fire. Vanhehe sekakriyayaam अन्वय योग्यता नास्ति. Okay, द्रव्यस्यैव sekakriyayaam योग्यता. It is only a fluid, a liquid which has the yogyata of being associated with the action of sprinkling. So that is why you cannot make a statement like vanhina sinchati. There is no shabda bodha. And tatparya. So these are all essential before you relate things to each other. Evam chatra shakti grahe padarthopasthityam satyam yadi yogyata asti तदैव परस्पर अन्वयः भवति. अत्र तु योग्यता एव नास्ति. अतः संबंध सामान्येनापि परस्परम् अन्वयः न भवति. योग्यता नाम का? What is this योग्यता इति प्रश्नः. एकपदार्थे अपरपदार्थ संबंधः योग्यता इति चेत् न. You cannot simply define it as एकस्मिन् पदार्थे अपरस्य पदार्थस्य संबंधः. One padartha being related to other padartha is yogyata. Only that cannot be yogyata. Kimartham? Anvaya prayojaka rupavatvasya tathatvat. Ekam udaharanam diyate. Eka padarthe apara padartha sambandha matram yogyata na. It is not just that one word being related to the other is yogyata. Eka padarthe अपरा पदार्थ संबंध प्रयोजक रूपवत्वम. That other padartha should have a rupa which can enable it to have the sambandha with the padartha. Okay, so if you have two padarthas, you just can't relate them to each other. One of them should have a rupa which will enable it to get associated with the other padartha. So an example they give is jalam ahara. Bring water. Ghatena jalam ahara ityasti. Ghataha karanattvena anveti aharane. Jalasya aharane. Here, yadi eka padarte apara padartha sambandhaha. One padartha being related to other is yogyata. Sushira ghatasyapi karanattvena anvayapattihi. Even a pot with holes could be related as karana for aharana. Okay, which is not desired. A pot with holes does not have yogyata for being a karana for aharana. Etadeva apara padartha sambandha prayojaka rupavatvam. Tasya rupam ghata padarthasya yad rupam tat aharana padartha sambandham prayojayet. Yadi छिद्रः अस्ति घटः तर्हि आहरण संबंध प्रयोजक रूपवत्वं नास्ति. यत्तु अच्छिद्रः घटः तस्यैव योग्यता आहरणे करणत्वेन अन्वयस्य. अतः एकपदार्थे अपरपदार्थ संबंध प्रयोजक रूपवत्वं योग्यता इत्युच्यते. क्रियात्वम् एव हि कारकान्वयितावच्छेदकम्. कारकैः सह अन्वयं प्राप्तुं किम् अपेक्षितं? क्रियात्वम् अपेक्षितम्. Okay, so that is why what he is saying is pakam kritavan tatra mimamsakairuktam prakrityarthah karma pratyayarthah karta tayoho kriyakaraka bhavena अन्वयः मास्तु संबंध सामान्येन अन्वयः भवतु इति चेत् संबंध सामान्येनापि अन्वयः न भवति. कुतः? योग्यता विरहात्. तत्र तु योग्यता एव नास्ति. क्रियात्वम् अस्ति चेदेव कारक संबंधः कारकेन अन्वेतुं योग्यता भवति. क्रियात्वस्य अभावे कारकाणां येन केनापि संबंधेन अन्वयः न भवति.
पूर्वं यदुदाहरणमुक्तं ज्योतिष्टोमेन यजेत अत्र प्रकृत्यर्थः यागः प्रत्ययार्थः भावना तत्र भावनायां क्रियात्वम् अस्ति अतः करणकारकस्य यागस्य अन्वयः सम्भवति सः सम्बन्धः यः को वा भवतु यू कैन डिफाइन दैट सम्बन्ध ईदर एज अ कारक सम्बन्ध और अ सम्बन्ध सामान्य but the yogyata is provided by that kriyatva in bhavana. In this case, if one is karta and the other is karma, there is no kriyatva, so you cannot relate them to each other by any kind of sambandha. Etadeva paninina karake iti adhikarah kriyate. कारके इत्युक्त्वा ध्रुवमपाये अपादानम् इत्यादि अतः अधिकारात् क्रियान्वयिनामेव कर्त्रादि संज्ञाविधानम् यत्र क्रियान्वयः अस्ति तत्रैव कर्ता कर्म इत्यादि व्यवहारः सम्भवति यदि क्रियान्वयित्वं नास्ति तर्हि कर्तृत्वम् अपि न भवति कर्मत्वमपि न भवति तयोरन्वयः वा कथं भवेत् इति प्रश्नः. Okay, so we will stop here. Just one moment please. Okay, we'll stop here and continue in the next class. Parashvaha Vargah. So the next class is on Thursday. I need to go somewhere, so we will not read the karikas. Please read the karikas on your own. We'll continue in the next class. Shri Lakshmi Ramanam Naumi Gauri Ramana Rupinam Sphota Rupanya Tasarvan Jagadetad Vivartate. Dhanyavada.